गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तमुपास्महे वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीगुरुभ्यो नमः। हरिः ओम्। लक्ष्मणस्य तु तद्वाक्यं निशम्य परमाद्भुतं सुप्रीतश्चाभवद्रामो वाक्यम् एतदुवाचः दुर्लभस्त्वीदृशो बन्धुः अस्मिन् काले विशेषतः यादृशस्त्वं महाबुद्धे मम सौम्यमनोनुगः यच्च मे हृदयं किञ्चित् वर्तते शुभलक्षणा तन्निशामय च श्रुत्वा कुरुष्व वचनं मम। चत्वारो दिवसाः सौम्या कार्यं पौरजनस्य वै अकुर्वाणस्य सौमित्रे तन्मे मर्माणि कृन्तति आहूयन्तां प्रकृतयः पुरोधा मन्त्रिणस्तदा कार्यार्थिनश्च पुरुषाः स्त्रियश्च पुरुषर्षभः पौरकार्याणि यो राजा न करोति दिने दिने संवृते नरके घोरे पतितो नात्र संशयः श्रूयते हि पुरा राजा नृगो नाम महायशाः बभूव पृथिवीपालो ब्रह्मण्यः सत्यवाक्शुचिः स कदाचित् गवां कोटिः सवत्साः स्वर्णभूषिताः नृदेवो भूमिदेवभ्यः पुष्करेषु ददौ नृपः ततः संगाद्गता धेनुः सवत्सा स्पर्शिता नघा ब्राह्मण्यस्य हिताग्नेश्च दरिद्रोऽस्योंच वर्तिनः सनष्टाङ्गां क्षुधार्तो वै अन्विष्यन्त्यस्त्र तत्र च नापश्यन् सर्वराज्येषु संवत्सरगणान् बहून् ततः कनखलं गत्वा जीर्णवत्सां निरामयां ददर्शगां स्वकां धेनुं ब्राह्मणस्य निवेशने अथ तां नामधेयेन स्वकेनोवाच सद्विजः आगच्छ सबलेत्येवं सा तु शुश्रावगौस्वरं तस्य तु सर्वमाज्ञाय क्षुधार्तस्य द्विजस्य वै अन्वगात् पृष्ठतः सागौः गच्छन्तं पावकोपमं योऽसि पालयते विप्रः सोऽपि गाम् अन्वगाद्धृतं गत्वा तं ऋषिमाचष्ट मम गौरिति सत्वरं स्पर्शिता राजसिंहेन मम दत्ता नृगेणः तयोर्ब्राह्मणयोर्वादो महानासीद्विपश्चितोः विवदन्तौ ततोऽन्योन्यं दातारम् अभिजग्मतुः तौ राजभवनद्वारे न प्राप्तौ नृगशासनम् अहोरात्राण्यनेकानि वसन्तौ क्रोधमीयतुः ऊचतुश्च महात्मानो तावुभौ द्विजसत्तमौ क्रुद्धौ परमसन्तप्तौ वाक्यं घोराभिसंहितम्
अर्थिनां कार्यसिद्ध्यर्थं यस्मात् त्वं नैषि दर्शनम् अदृश्यः सर्वभूतानां कृकलासो भविष्यसि बहुवर्षसहस्राणि बहुवर्षशतानि च स्वभ्रेऽस्मिन् कृकलासो वै दीर्घकालं वसिष्यसि उत्पत्स्यते हि लोकेऽस्मिन् यदूनां कीर्तिवर्धनः वासुदेव इति ख्यातो लोके पुरुषविग्रहः स ते मोक्षयिता राजन् तस्माच्चापाद्भविष्यति कृता च तेन कालेन निष्कृतिस्ते भविष्यति भारावतरणार्थं हि नरनारायणावुभौ उत्पत्स्येते महावीर्यौ कलो युग उपस्थिते एवं तौ शापमुत्सृज्य ब्राह्मणो विगतज्वरौ तां गां हि दुर्बलां वृद्धां ददतुर्ब्राह्मणाय वै एवं स राजा तं शापम् उपभुङ्क्ते सुदारुणं कार्यार्थिनां विमर्धो हि राज्ञां दोषाय कल्पते तच्शीघ्रं दर्शनं मह्यम् अभिवर्तन्तु कार्विणः सुकृतस्य हि कार्यस्य फलं नापैति पार्थिवः तस्माद्गच्छ प्रतीक्षस्व सौमित्रे कार्यवाञ्जनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 53 सर्गः एतत्फलं रामचन्द्रार्पणमस्तु 54 सर्गः प्रारम्भः रामस्य भाषितं श्रुत्वा लक्ष्मणः परमार्थविद् उवाच प्राञ्जलिर्वाक्यं राघवं दीप्ततेजसम् अल्पापराधे काकुत्स्थ द्विजाभ्यां शापयीदृशः महानृगस्य राजर्षेः यमदण्ड इवापरः श्रुत्वा तु पापसंयुक्तम् आत्मानं पुरुषर्षभा किमुवाच नृगो राजा द्विजौ क्रोधसमन्वितौ लक्ष्मणेनैव मुक्तस्तु राघवः पुनरब्रवीत् शृणु सौम्य यथा पूर्वं स राजा शापविक्षतः अथाध्वनिगतौ विप्रौ विज्ञाय स नृगस्तदा आहूय मन्त्रिणः सर्वान् नैगमान् स पुरोधसः तानुवाच नृगो राजा सर्वाश्च प्रकृतिस्तथा दुःखेन सुसमाविष्टः श्रूयतां मे समाहितैः नारदः पर्वतश्चैव मम दत्त्वा महद्भयं गतौ त्रिभुवनं भद्रौ वायुभूतौ अनिन्दितौ कुमारोऽयं वसुर्नाम सदेवोऽध्याभिषिच्यतां स्वभ्रं च यत्सुखस्पर्शं क्रियतां शिल्पिभिर्मम यत्राहं संक्षयिष्यामि शापं ब्राह्मण निस्मृतं वर्षघ्नमेकं स्वभ्रं तु हिमघ्नम् अपरं तथा ग्रीष्मघ्नं तु सुखस्पर्शम् एकं कुर्वन्तु शिल्पिनः फलवन्तश्च ये वृक्षाः पुष्पवत्यश्च या लताः विरोप्यतां बहुविधाः छायावन्तश्च गुल्मिनः क्रियतां रमणीयं च स्वभ्राणां सर्वतो दिशं सुखमत्र वसिष्यामि यावत्कालस्य पर्ययः पुष्पाणि च सुगन्धीनि क्रियतां तेषु नित्यशः परिवार्य यथा मे स्युः अद्यर्थं योजनं तथा एवं कृत्वा विधानं स सन्धिदेशवशुं तथा धर्मनित्यः प्रजापुत्र क्षत्रधर्मेण पालय प्रत्यक्षन्ते यथा शापो द्विजाभ्यां मयि पातितः नरश्रेष्ठः सरोषाभ्याम् अपरे अपराधेऽपि तादृशे मा कृधास्तनु संतापं मत्कृतेऽपि नरर्षभा कृतान्तः कुशलः पुत्र येनास्मि व्यसनीकृतः प्राप्तव्यान्येन प्राप्नोति गन्तव्यान्येन गच्छति लब्धव्यान्येव लभते दुःखानि च सुखानि च पूर्वे जात्यन्तरे वत्स मा विषादं कुरुष्वमः एवमुक्त्वा नृगस्तत्र सुतं राजा महायशाः
स्वभ्रं जगाम सुकृतं वासाय पुरुषर्षभा एवं प्रविश्यैव नृपस्तदानीं स्वभ्रं महारत्नविभूषितं तत् सम्पादयामास तदा महात्मा शापं द्विजाभ्यां हि वृषा विमुक्तम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 54 सर्गः ఏదత్ఫలం రామచంద్రార్పణమస్తు. మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. హరి ఓం.